हरिः ओं गणानां त्वा गणपतिगं हवामहे प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम आहवजानि गर्भधमात्मजासि गर्भधम् गायत्री त्रिष्टो जगतनुष्टपङ्क्त्यासः बृहदुष्ण्यः खगवसौचिभिः शम्यन्तु त्वा द्विपदा च चतुष्पदा त्रिपदा च जगट्पदाः विषन्दा च शतछन्दाः सूचिभिः शम्यन्तु त्वा सहसोमा सहछन्दसा पुरतः सप्रमारिकयः सप्ततैव्याः पूर्वेखां पन्थामनुद्रशधीरा अन्वाले वीरेरशोन्न रश्मिनय जाग्रतो दूरमुदैति दैवं ददु सप्तशतथैवेति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यवसौ मनीषिणो यज्ञे कृणवञ्चविदधेवुदीराः यतपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुतशीतो धृतिशय ज्योतिरमृतं प्रजासो यस्मान्दर्थे किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु ये